जब जुड़े लोग से लोग, वोट से वोट बने, तब लोकतंत्र का सिस्टम। मतदाता जुड़ते जाए बने तब ऐसा नया कनेक्शन, मतदाता जंक्शन, हैशटैग मतदाता जंक्शन, मतदाता जंक्शन, हैशटैग मतदाता जंक्शन। मैं मोहन स्वरूप भटिया बोल रहा हूँ। मेरी आयु इस समय 89 वर्ष और मतदान मात्र इतना नहीं है कि हम मतदान केंद्र पर जा रहे हैं और अपना मत दे रहे हैं। इसमें हमको अपना योगदान इस रूप में करना है कि हमारे प्रत्याशी वो विजयी हों जो कि योग्य हों, सेवाभावी हों। मित्राणि, भवद्भिः लोककलायाः क्षेत्रेण सम्बद्धस्य सामाजिक कार्यकर्तुः पद्मश्री सम्मानितस्य मोहन स्वरूप भाटिया वर्यस्य वक्तव्यं श्रुतम्। अहं भवन्तं ज्ञापयितुम् इच्छामि यत् एते 89 वयसः सन्ति। एतेषां विचारान् श्रुत्वा भवद्भ्यः अपि स्फूर्तिः आगता वा मतदानाय? सन्नद्धः भवेयुः मतदानाय। एषमो लोकसभा निर्वाचनाय अभियानवाक्यमस्ति निर्वाचनस्य पर्व देशस्य गर्व इति। मित्राणि, अनेन सहैव स्वागतमस्ति भवतां मतदाता जंक्शन कार्यक्रमे। बन्धो, भारतमस्ति उत्सवानां देशः। अत्र विविधतायाम् एकता विद्यते। सत्यमेव। पर्वोत्सवाः एतद्देशम् एकस्मिन् सूत्रे निबध्य जनानां जीवने उत्साहं पूरयन्ति। आम्, भारतस्य सर्वे नागरिकाः निजकार्याणि अपि अनया भावनया कुर्वन्ति। यथा इदानीं 24-20सहस्रतमे वर्षे सम्पूर्ण देशे लोकसभायाः निर्वाचनानि भवन्ति। सत्यं, कियान् उत्साहः, कियती प्रतीक्षा च भवति अस्मभ्यम् एतस्य पर्वणः। तत्तु अस्ति एव। इदं 5 वर्षेषु आगम्यमानं महापर्व ज्ञातव्यम्। इदं पर्व अपि स्वस्य मतदानेन, स्वस्य व्यवहारेण, वस्त्राणां सन्नद्धतया च समम् आमानयन्ति। भवन्तः किं कथयन्ति? निर्वाचनपर्व वयमपि उत्साहेन समम् आमानयाम। आम्, एवं हि। आगच्छन्तु, इदानीं चलामः रमेशवर्यस्य गृहे। पश्यामः तत्र किं प्रचलति। चलामः। आयान्तु। अद्य तु गृहस्य परिवेशः परिवर्तितः अनुभूयते। अहो पिताश्री, पश्यन्तु, मात्र कियत् सुन्दरं रङ्गचित्रं निर्मितम् अस्ति। अहो, अति सुन्दरं रङ्गचित्रमस्ति। पश्यत्, कियत् सुन्दरं लिखितमस्ति। निर्वाचनस्य पर्व। रङ्गचित्रे मतदानकेन्द्रे मतदानस्य सुन्दरविधया निर्मितमस्ति। आम्, अनुमीयते यत् अमुमेव मतदानकेन्द्रं मत्वा अत्रैव तिष्ठेयम्। परं गृहाभ्यन्तरात् भोजनस्य सुगन्धः आयाति। अहो सुन्दरं पिताश्री। सा कुत्र स्थातुम् अनुमति प्रदास्यति? अहो, कस्मै एतावत् सुन्दरं भोजनं निर्मीयते? इदानीम् एतदपि विवरणं प्रदातव्यं किम्? यत् अद्य गृहे स्वादुभोज्यपदार्थः किमर्थं निर्मीयन्ते? यदा महापर्वणः सज्जताः क्रियन्ते तस्मात् पूर्वं किञ्चित्तु पर्वणः परिवेशः निर्मातव्यः भवति न वा? सत्यं सत्यं। यथा पर्वसु स्वादुभोज्य वस्तूनि निर्मीयन्ते तथैव वयं सर्वे निर्वाचनस्य पर्व आमानयामः। अतः उत्सवस्य आचरणं तु भवत्येव। भवतु तु एव। पश्यत, निर्वाचनात् प्राक् वयं जागरूकस्थितौ भवामः। यतोहि अनेनैव परिवेशः निर्मिष्यते। अथ निर्वाचनस्य पर्व वयं हर्षोल्लासेन आमानयिष्यामः। अवश्यम् अवश्यम् आदित्यबन्धो। आम् पिताश्री। पश्यन्तु, यथा वयं पर्वोत्सवेषु सर्वप्रथमं सूचिपत्रं निर्मास्यामः यत् किं किं कर्तव्यं, किं किं क्रेतव्यं, कीदृशः परिधानः भवेत् इति, तथैव निर्वाचनस्य अस्मिन् पर्वणि अपि अस्माभिः सज्जता कर्तव्या। कस्मिन् समये मतदानाय गन्तव्यं, कस्मै मतदानं प्रदातव्यं, तदर्थं KYC अर्थात् नो योर मोबाइल ऐप इत्यस्मिन् प्रत्याशिनः विवरणं द्रष्टव्यम्। अथ च तत्र द्रष्टव्यम् इदमस्ति यत् तस्य प्रत्याशिनः आपराधिकं विवरणं तु नास्ति। मतदाता सूच्यां पुष्ट्या समं स्वस्य एकं सचित्रम् अभिज्ञानपत्रम् अपि आवश्यकम् अस्ति। सत्यं, बहु सुन्दरं विवरणं प्रदत्तं भवता। अरे पिताश्री, एकः विचारः मम पार्श्वे अपि अस्ति।
शृण्वन्तु, एकः विचारः अस्य पार्श्वे अपि अस्ति। अस्मिन् समये यदा वयं मतदानाय गमिष्यामः तदा सामान्यानि गृहवस्त्राणि धृत्वा न हि गमिष्यामः, सज्जीभूय इति सुन्दरसुशीलजनाः इव गमिष्यामः। आम्, येन सर्वे प्रक्ष्यन्ति यत्र कुत्र गमिष्यथ। वयं च गौरवेण कथयिष्यामः निर्वाचनस्य महापर्व आमानयितुम्। तेरे मुल्क को हरदम तेरा साथ है जरूरी, तेरी आवाज भी जरूरी, तेरा वोट भी जरूरी, तेरी आवाज भी जरूरी, तेरा वोट। बन्धु, निर्वाचनायोगेन स्वच्छं सुरक्षितं च वातावरणं कल्पितम् अस्ति। बहुषु स्थलेषु मतदातृभ्यः अभ्यर्थनायाः उद्घोषवाक्यानि भित्तिपटेषु लिखितानि सन्ति। आम्, मयापि दृष्टं यथा निर्वाचनस्य पर्व देशस्य गर्व, मम प्रथममतं देशाय। अरे वाह, सुन्दरं, शोभनम्। मतदानमेव किमपि न अहं मतं सत्यं करिष्यामि। सत्यं, भवतः सदृशेभ्यः जनेभ्यः विशेषः मतदानस्य दिवसः अस्ति। मतदानदिवसः अवकाशस्य दिनं नैव। अरे पश्य पश्य, कथं वदति तव माता। सत्यं तु वदति मम माता। अरे अप्सर, अहं कदा विश्रामं करोमि? अहं तु सर्वप्रथमं मतदानाय गच्छामि, यतोहि अहं मन्ये यत् कोऽपि मतदाता मतदानात् वञ्चितः मा स्यात्। आम्, अनेन जागरूकता विचारेण स्मरणेन आगतं यत् अद्य अस्माकं सामुदायिककेन्द्रे निर्वाचने आवश्यकबिन्दवः ध्यातुं जनानां जागरणाय च लघुनाटिकायाः आयोजनम् अभवत्। लघुनाटिका? भई सुन्दरम्, अतिसुन्दरम्। आम्, कथं मतदानं करणीयमिति, कथं भवद्भिः ईवीएम यन्त्रस्य पिञ्जम् आपीड्य आगम्यमाना बीप् ध्वनिः श्रोतव्य। तथा च गृहे दिव्याङ्गजनेभ्यः वृद्धेभ्यश्च सक्षम ऐप् इति तन्त्रं कथं कार्यं करोति। पोस्टल बैलेट अर्थात् प्रेष्य मतपत्र सौविध्यं 85 वर्षाधिकेभ्यः वृद्धजनेभ्यः अथ च दिव्याङ्गजनेभ्यः मिलति। अहो, एतावत् विवरणम्। आम्, एतादृशम् अन्यं विवरणम् अपि जापयन्ति स्म। माते, आम्, अस्माभिः अपि अद्य महाविद्यालये बहूनि भित्तिपत्राणि निर्मितानि। लेट्स् वोट् मैराथन् अर्थात् आगच्छ मतदानं कुर्मः इति धावनस्य आयोजने अपि भागो गृहीतः। धावनम्? ओह सुन्दरम्। निर्वाचनायोगः निजकार्ये किञ्चिदपि नैयून्यं न विदधाति। आयोगः भवद्भ्यः सूचनां यच्छति। भवतु नाम आकाशवाणी, दूरदर्शनं, समाचारपत्रं, दूरभाषा अथ च विद्युत् सेवायाः, जलसेवायाः च शुल्कपत्रेषु अपि मतदानाय अध्यर्थना सन्देशः भवति। अतः परमपि यदि वयं मतदानात् पृथक् भवामः तदिदं समीचीनम् अस्ति वा? एतत्तु कथमपि न समीचीनम्। अथ किं बहुना, इदानीं तु रेलस्थात्रेषु, विमानपत्तनेषु अपि अस्मभ्यं मतदातृभ्यः मतदानस्य महत्त्वं प्रतिपाद्यते। सत्यम्। तस्मादपि वयं मतदानात् दूरे स्थास्यामः। पश्यन्तु, पूर्णतया सत्यमुक्तं पिताश्री भवता। सम्प्रति न चलिष्यति कोऽपि व्याजः। मतदानाय गमनम् आवश्यकं, यतोहि मतदानमिव नास्ति किमपि मतदानमवश्यं करिष्यामो वयं। सुन्दरं सुन्दरम्। आदित्य, त्वमसि श्रेष्ठः। अयं निजपृष्ठम् अकारणमेव धुनोति। उत्साहवर्धनं तु भवत्येव। अथ किं? मीना, जानासि? त्वं तु जानासि, 24,2000 निर्वाचनेषु आहत्य 97 कोटि मतदातारः सन्ति। 97 कोटि? एतदर्थं 12 लक्ष मतदेयस्थलानि निर्मितानि सन्ति। 12 लक्षम्? आम्, 1.5 कोटि मतदानकर्मिणः निर्वाचनस्य दायित्वं निभालयन्ति। अनेन प्रतिमतस्वीकरणस्य उत्साहो दृश्यते निर्वाचनायोगे। अत एव अनेनोत्साहेन सह अस्माकमपि मतदानं भवत्येव। अरे, एकः सन्देशः आगतः। माता पिताश्री च मह्यं महाविद्यालयं गन्तव्यम्। अस्माकं महाविद्यालये अपि लोकतन्त्रभित्यां जागरूकताम् अथ निर्वाचनसम्बद्धविवरणं च चित्रमाध्यमेन प्रदीयन्ते। अहो, एतत्तु समीचीनः माध्यमः अस्ति। अहमपि अस्मिन् प्रतिभागं करोमि। अहो, सुन्दरं सुन्दरं। करोतु, अवश्यं करोतु। पुत्र, अवश्यं गच्छ। अहमपि पुरतः सर्वान् मेहन्दीं, रङ्गोलीं च इत्यनयोः माध्यमेन निर्वाचनस्य पर्वणि सहभागाय कथयामि। मया तु विचारितमपि।
किं विचारितं? विचारितं यत् कलान्यासे रङ्गचित्रे च किं प्ररचनं करणीयम्। अब वतन दबाएगा बटन अर्थात राष्ट्र सम्प्रति पिञ्जनम् आपीडयिष्यति। अहो, कियत् सुन्दरः विचारः। अब वतन दबाएगा बटन राष्ट्र सम्प्रति पिञ्जम् आपीडयिष्यति इति। अरे मीना, एकाम् अन्यां वार्तां कथयामि। किम्? इदानीं तादृशानि विशेषमतदानकेन्द्राणि अपि नैकेषु स्थलेषु निर्मीयन्ते। कीदृशानि पिताश्री? यानि स्थानीयकलायाः संस्कृते उत्पादनाञ्च चित्रं प्रस्तोष्यन्ति। अनेन सर्वेषां स्थानीयमतदातॄणां मतदानाय उत्साहः स्वमेव समेधते। अथ च ते मतदानस्य पर्वोत्साहेन आमानयितुं स्वस्य मतदानकेन्द्रे मतप्रदातुं गौरवम् अनुभवन्ति। यतोहि अयम् उत्सवः अस्ति निर्वाचनस्य समुचितप्रत्याशिनः चयनस्य। सत्यम्? तस्मादेव अस्ति निर्वाचनस्य पर्व अस्ति देशस्य गर्व। माते पिताश्री च अहं तु निर्गच्छामि महाविद्यालयं प्रति। अरे अरे, भोजनं तु स्वीकरोतु। मतदान देने जाएंगे भारत के लिए, भारत के लिए। मित्राणि, अयं परिवारः तु निर्वाचनस्य उत्सवम् आमानयितुं महदुत्साहितः अस्ति। अस्मभ्यं पूर्णा आशा अस्ति अन्ये श्रोतारः अपि निर्वाचने बृहत् संख्यायां भागं स्वीकरिष्यन्ति। आम्, अवश्यम्। आयान्तु शृण्मः किं कथयति मुख्य निर्वाचनायुक्तः राजीव कुमार महोदयः। चुनाव भारत के लोकतंत्र की गौरवशाली अभिव्यक्ति है। मतदान करने जैसा कुछ भी नहीं है। भारत निर्वाचन आयोग और इसके लाखों अधिकारियों ने आपके मतदान अनुभव को शांतिपूर्ण, सहज और सुखद बनाने के लिए पिछले 2 वर्षों में बहुत कड़ी मेहनत की। प्रत्येक मतदान केंद्र को ग्राउंड फ्लोर पर बनाया है। मतदान केंद्रों पर पीने के लिए पानी, शौचालय, शेड, रैंप, व्हीलचेयर, हेल्प डेस्क और वॉलंटियर्स प्रोवाइड किए हैं। कृपया वोट करने जरूर आएं। ये हमारा अनुरोध है, अपील है, आपसे विनती है। यह सच है कि गर्मी का मौसम है, आपको और हमें पूरी सावधानी बरतनी चाहिए, लेकिन मैं जानता हूं कि भारतीय मतदाताओं का जज्बा गर्मी को भी मात दे देगा। साथियों, मैं आपसे अपील करता हूं कि आप अपने घरों से बाहर आएं और मतदान करें। अपने परिवार और दोस्तों को भी वोट देने के लिए प्रेरित करें। मित्राणि, इदानीं शृण्वन्तु किं कथयति भवतां प्रियः अभिनेता आयुष्मान खुराना। 101 बहाने हैं वोट ना डालने के, पर इस चुनाव के पर्व में एक ही रीजन काफी है वोट डालने का। वो है हमारी रिस्पॉन्सिबिलिटी, देश और हमारे फ्यूचर के लिए। चलो सब मिलकर मनाते हैं इस चुनाव के पर्व को गर्व के साथ। दोस्तों, हम हैं एक सबसे बड़ी डेमोक्रेटिक कंट्री के सिटीजन्स, जिसकी बुनियाद है वोटिंग। और यकीन मानिए, नथिंग लाइक वोटिंग, एंड आई स्वेयर आई वोट फॉर श्योर। आप भी जरूर जरूर मतदान करें। स्मरन्तु मित्राणि, अस्माकम् इदं पर्व निर्वाचनस्य पर्व अस्ति। अस्माकं समेषां सक्रिय प्रतिभागिता मतदानेन एव पूर्णा भवति। आम्, निश्चयेन। अतः स्वस्य मताधिकारस्य प्रयोगः अवश्यः करणीयः। इदानीं समयः अस्ति श्रोतृभ्यः प्रश्नस्य। मित्राणि, भवन्तः स्वीय उत्तराणि अस्मभ्यम् आगामि सोमवासरं यावत् अवश्यं प्रेषयन्तु। सहैव स्वस्य नाम, निवास, संकेतादि दूरभाषक्रमाङ्कम् अवश्यं लिखित्वा प्रेषयन्तु, येन भवतां लिखिते संकेते प्रमाणपत्रं, पुरस्कारं च प्रेषयितुं शक्नुमः। भवन्तः अस्मभ्यं स्वस्य उत्तरम् अस्माकं वाट्सएप क्रमाङ्के 9999031950 इति संख्यायां प्रेषयन्तु। अधुना समयः अस्ति अद्यतनप्रश्नस्य। अद्यतनप्रश्नः अस्ति यत् मतदानात् पूर्वं प्रत्याशिनां पूर्णविवरणं भवन्तः केन मोबाइल ऐप अर्थात् केन तन्त्रेण स्वीकर्तुं शक्नुवन्ति। अपि च विकटाङ्कस्य विजेतुः नाम अस्ति उत्तराखण्डस्य अल्मोड़ा जनपदात् दीपिका पन्तः। समीचीनम् उत्तरमस्ति ऑप्शन डी। आम्, भवते भूरिशो वर्धापनानि। मित्राणि, प्रसन्नाः सन्तु, दक्षाः च सन्तु, जागरूकाः सन्तु। पुनर्मिलामः अग्रिमे शुक्रवासरे अस्मिन्नेव समये।
तावत्पर्यन्तम् अनुज्ञापयन्तु अस्मान्। नमस्कारः। मतदाता जंक्शन मतदाता जंक्शन मतदाता जंक्शन मतदाता जंक्शन।